ओम श्री गणेशाय नमः। ओम श्री गणेश प्रातः स्मरण स्तोत्रम्। प्रातः स्मरामि गणनाथ मनाथ बन्धुं सिन्दूरपूर परिशोभित गण्डयुग्मम् उदण्ड विघ्न परिखण्डन चण्ड दण्ड माखण्डलादिसुरनायक वृन्दवन्दम् प्रातर्नमामि चतुराननवद्यमान मेच्छानुकूलमखिलं च वरं ददानम् तं तुन्दिलं द्विरसनाधिपयज्ञसूत्रम् पुत्रं विलासचतुरं शिवयोः शिवाय प्रातर्भजाम्यभयदं खलु भक्तिशोक दावानलं गणविभुं वरकुञ्जरास्यम् अज्ञानकानन विनाशन हव्यवाह मुत्साहवरदनमहं सुतमेश्वरस्य श्लोकत्रयमिदं पुण्यं सदा साम्राज्यदायकं प्रातरुत्थाय सततं यः पठेत् प्रयतः पुमान् प्रातः स्मरामि गणनाथ मनाथ बन्धुं सिन्दूरपूर परिशोभित गण्डयुग्मम् उदण्ड विघ्न परिखण्डन चण्ड दण्ड माखण्डलादिसुरनायक वृन्दवन्दम् प्रातर्नमामि चतुराननवद्यमान मेच्छानुकूलमखिलं च वरं ददानम् तं तुन्दिलं द्विरसनाधिपयज्ञसूत्रम् पुत्रं विलासचतुरं शिवयोः शिवाय प्रातर्भजाम्यभयदं खलु भक्तिशोक दावानलं गणविभुं वरकुञ्जरास्यम् अज्ञानकानन विनाशन हव्यवाह मुत्साहवरदनमहं सुतमेश्वरस्य श्लोकत्रयमिदं पुण्यं सदा साम्राज्यदायकं प्रातरुत्थाय सततं यः पठेत् प्रयतः पुमान् प्रातः स्मरामि गणनाथ मनाथ बन्धुं सिन्दूरपूर परिशोभित गण्डयुग्मम् उदण्ड विघ्न परिखण्डन चण्ड दण्ड माखण्डलादिसुरनायक वृन्दवन्दम् प्रातर्नमामि चतुराननवद्यमान मेच्छानुकूलमखिलं च वरं ददानम् तं तुन्दिलं द्विरसनाधिपयज्ञसूत्रम् पुत्रं विलासचतुरं शिवयोः शिवाय प्रातर्भजाम्यभयदं खलु भक्तिशोक दावानलं गणविभुं वरकुञ्जरास्यम् अज्ञानकानन विनाशन हव्यवाह मुत्साहवरदनमहं सुतमेश्वरस्य श्लोकत्रयमिदं पुण्यं सदा साम्राज्यदायकं प्रातरुत्थाय सततं यः पठेत् प्रयतः पुमान् प्रातः स्मरामि गणनाथ मनाथ बन्धुं सिन्दूरपूर परिशोभित गण्डयुग्मम् उदण्ड विघ्न परिखण्डन चण्ड दण्ड माखण्डलादिसुरनायक वृन्दवन्दम् प्रातर्नमामि चतुराननवद्यमान मेच्छानुकूलमखिलं च वरं ददानम् तं तुन्दिलं द्विरसनाधिपयज्ञसूत्रम् पुत्रं विलासचतुरं शिवयोः शिवाय प्रातर्भजाम्यभयदं खलु भक्तिशोक दावानलं गणविभुं वरकुञ्जरास्यम् अज्ञानकानन विनाशन हव्यवाह मुत्साहवरदनमहं सुतमेश्वरस्य श्लोकत्रयमिदं पुण्यं सदा
साम्राज्यदायकम् प्रातरुत्थाय सततं यः पठेत् प्रयतः पुमान् प्रातः स्मरामि गणनाथमनाथ बन्धुम् सिन्दूरपूरपरिशोभितगण्डयुग्मम् उदण्डविघ्नपरिखण्डनचण्डदण्ड माखण्डलादिसुरनायकवृन्दवन्दम् प्रातर्नमामि चतुराननवद्यमान मेच्छानुकूलमखिलं च वरं ददानम् तं तुन्दिलं द्विरसनादिपयज्ञसूत्रं पुत्रं विलासचतुरं शिवयोः शिवाय प्रातर्भजाम्यभयदं खलु भक्तिशोक दावानलं गणविभुं वरकुञ्जराश्यम् अज्ञानकाननविनाशन हव्यवाह मुत्साहवरदनमहं सुतमेश्वरस्य श्लोकत्रयमिदं पुण्यं सदा साम्राज्यदायकम् प्रातरुत्थाय सततं यः पठेत् प्रयतः पुमान् प्रातः स्मरामि गणनाथमनाथ बन्धुम् सिन्दूरपूरपरिशोभितगण्डयुग्मम् उदण्डविघ्नपरिखण्डनचण्डदण्ड माखण्डलादिसुरनायकवृन्दवन्दम् प्रातर्नमामि चतुराननवद्यमान मेच्छानुकूलमखिलं च वरं ददानम् तं तुन्दिलं द्विरसनादिपयज्ञसूत्रं पुत्रं विलासचतुरं शिवयोः शिवाय प्रातर्भजाम्यभयदं खलु भक्तिशोक दावानलं गणविभुं वरकुञ्जराश्यम् अज्ञानकाननविनाशन हव्यवाह मुत्साहवरदनमहं सुतमेश्वरस्य श्लोकत्रयमिदं पुण्यं सदा साम्राज्यदायकम् प्रातरुत्थाय सततं यः पठेत् प्रयतः पुमान् प्रातः स्मरामि गणनाथमनाथ बन्धुम् सिन्दूरपूरपरिशोभितगण्डयुग्मम् उदण्डविघ्नपरिखण्डनचण्डदण्ड माखण्डलादिसुरनायकवृन्दवन्दम् प्रातर्नमामि चतुराननवद्यमान मेच्छानुकूलमखिलं च वरं ददानम् तं तुन्दिलं द्विरसनादिपयज्ञसूत्रं पुत्रं विलासचतुरं शिवयोः शिवाय प्रातर्भजाम्यभयदं खलु भक्तिशोक दावानलं गणविभुं वरकुञ्जराश्यम् अज्ञानकाननविनाशन हव्यवाह मुत्साहवरदनमहं सुतमेश्वरस्य श्लोकत्रयमिदं पुण्यं सदा साम्राज्यदायकम् प्रातरुत्थाय सततं यः पठेत् प्रयतः पुमान् प्रातः स्मरामि गणनाथमनाथ बन्धुम् सिन्दूरपूरपरिशोभितगण्डयुग्मम् उदण्डविघ्नपरिखण्डनचण्डदण्ड माखण्डलादिसुरनायकवृन्दवन्दम् प्रातर्नमामि चतुराननवद्यमान मेच्छानुकूलमखिलं च वरं ददानम् तं तुन्दिलं द्विरसनादिपयज्ञसूत्रं पुत्रं विलासचतुरं शिवयोः शिवाय प्रातर्भजाम्यभयदं खलु भक्तिशोक दावानलं गणविभुं वरकुञ्जराश्यम् अज्ञानकाननविनाशन हव्यवाह मुत्साहवरदनमहं सुतमेश्वरस्य श्लोकत्रयमिदं पुण्यं सदा
साम्राज्यदायकम् प्रातरुत्थाय सततं यः पठेत् प्रयतः पुमान्। प्रातः स्मरामि गणनाथमनाथ बन्धुम् सिन्दूरपूरपरिशोभितगण्डयुग्मम् उदण्डविघ्नपरिखण्डनचण्डदण्ड माखण्डलादिसुरनायकवृन्दवन्दम्। प्रातर्नमामि चतुराननवद्यमान मेच्छानुकूलमखिलं च वरं ददानम्। तं तुन्दिलं द्विरसनादिपयज्ञसूत्रम् पुत्रं विलासचतुरं शिवयोः शिवाय। प्रातर्भजाम्यभयदं खलु भक्तिशोक दावानलं गणविभुं वरकुञ्जराश्यम्। अज्ञानकाननविनाशन हव्यवाह मुत्साहवरदनमहं सुतमेश्वरस्य। श्लोकत्रयमिदं पुण्यं सदा साम्राज्यदायकम् प्रातरुत्थाय सततं यः पठेत् प्रयतः पुमान्। प्रातः स्मरामि गणनाथमनाथ बन्धुम् सिन्दूरपूरपरिशोभितगण्डयुग्मम् उदण्डविघ्नपरिखण्डनचण्डदण्ड माखण्डलादिसुरनायकवृन्दवन्दम्। प्रातर्नमामि चतुराननवद्यमान मेच्छानुकूलमखिलं च वरं ददानम्। तं तुन्दिलं द्विरसनादिपयज्ञसूत्रम् पुत्रं विलासचतुरं शिवयोः शिवाय। प्रातर्भजाम्यभयदं खलु भक्तिशोक दावानलं गणविभुं वरकुञ्जराश्यम्। अज्ञानकाननविनाशन हव्यवाह मुत्साहवरदनमहं सुतमेश्वरस्य। श्लोकत्रयमिदं पुण्यं सदा साम्राज्यदायकम् प्रातरुत्थाय सततं यः पठेत् प्रयतः पुमान्। प्रातः स्मरामि गणनाथमनाथ बन्धुम् सिन्दूरपूरपरिशोभितगण्डयुग्मम् उदण्डविघ्नपरिखण्डनचण्डदण्ड माखण्डलादिसुरनायकवृन्दवन्दम्। प्रातर्नमामि चतुराननवद्यमान मेच्छानुकूलमखिलं च वरं ददानम्। तं तुन्दिलं द्विरसनादिपयज्ञसूत्रम् पुत्रं विलासचतुरं शिवयोः शिवाय। प्रातर्भजाम्यभयदं खलु भक्तिशोक दावानलं गणविभुं वरकुञ्जराश्यम्। अज्ञानकाननविनाशन हव्यवाह मुत्साहवरदनमहं सुतमेश्वरस्य। श्लोकत्रयमिदं पुण्यं सदा साम्राज्यदायकम् प्रातरुत्थाय सततं यः पठेत् प्रयतः पुमान्। ओम श्री गणेश प्रातः स्मरण स्तोत्रम्।